अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालधृतराष्ट्रं च तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनं सायंकाले पठेन्नित्यं प्रातःकाले विशेषतः। तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। इति श्रीनवनागस्तोत्रं सम्पूर्णम्।